अस्य श्री आदित्य हृदय स्तोत्र महामंत्रस्य अगस्त्यो भगवान ऋषिः अनुष्टुप छंदः श्री आदित्यात्मा सूर्यनारायणो देवता सर्वत्र जय सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। जयतु जयतु सूर्यं सप्तलोकैकदीपं किरणशमितपापं क्लेशदुःखस्य नाशम् अरुणनिगमगम्यं चादिमादित्यमूर्तिं सकलभुवनवन्द्यं भास्करं तं नमामि। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याभ्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वानरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मकोहेश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पादिगभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्धप्रजापतिः महेन्द्रो धनधक्कालो यमः सोमो यमाम्पतिः पितरो वसवः साध्या शशिनौ मरुदो मनुः वायुर्वह्निप्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यसविता सूर्यखकः पूषा गभस्तिमान् सुवर्णसदृशो भानु हिरण्यरेतादिवाकरः हरिदश्वसहस्रार्चि सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनशम्भुस्सष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भशिशिरस्तपनो भास्करो रविः अग्निगर्भोदिधे पुत्रशङ्खशिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारकः घनवृष्टिरपां मित्रो विन्ध्यवीधिप्लवङ्गमः आतपीमण्डली मृत्युपिङ्गळसर्वतापनः कविर्विश्वो महातेजा रक्तसर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नम पद्मप्रबोधाय मार्तांडाय नमो नमः ब्रह्मेशानच्युतेशाय सूर्याय आदित्यवर्चसे भास्वदे सर्वभक्षाय रौद्राय वभुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषाम्पदये नमः तप्तचामीकराभाय वन्यये विश्वकर्मणे नमस्तमोभिनिघ्नाय ऋजये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष तुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशक्रतवश्चैव क्रतूनां फलमेव च ज्ञानिकृत्यानि लोकेषु सर्व एष रविप्रभुः येनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव कूजस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि। एवमुक्त्वा तदागस्त्यो जगाम च यथा गतम् एतच्छ्रुत्वा महातेज नष्टशोकोऽभवत्तदा धारयामास सुप्रीतो राघवप्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराजम्यश्रुचर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महदावते तस्य धृतोऽभवत् अथ रविरवधन्निरीक्ष्य रामं
मुदितमनाः परमं प्रहृष्यमाणः निशिचरपति संक्षयं विधित्वा सुरगणमध्यकतो वशस्त्वरेति सूर्यं सुन्दरलोकनाथममृतं वेदान्तसारं शिवं ज्ञानं ब्रह्ममयं सुरेशं अमलं लोकैकचित्तं स्वयं इन्द्रादित्यनराधिपं सुरगुरुं त्रैलोक्यचूडामणिं विष्णुब्रह्मशिवस्वरूपहृदयं वन्दे सदा भास्करं भानो भास्कर मार्ताण्डचण्डरश्मे दिवाकर आयुरारोग्यमैश्वर्यं विद्यां देहि नमोऽस्तु ते। ॐ अस्य श्री आदित्यहृदयस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः श्री आदित्यात्मा सूर्यनारायणो देवता सर्वत्र जय सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। जयतु जयतु सूर्यं सप्तलोकैकदीपं किरणशमितपापं क्लेशदुःखस्य नाशम् अरुणनिगमगम्यं चादिमादित्यमूर्तिं सकलभुवनवन्द्यं भास्करं तं नमामि। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वानरीन्वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मकोहेश्य तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पादिगभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्धप्रजापतिः महेन्द्रो धनधक्कालो यमः सोमो यमाम्पतिः पितरो वसवः साध्या शशिनौ मरुतो मनुः वायुर्वह्निप्रजाप्राणऋतुकर्ता प्रभाकरः आदित्यसविता सूर्यखः पूषागभस्तिमान् सुवर्णसदृशो भानु हिरण्यरेतादिवाकरः हरिदश्वसहस्रार्चि सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुःष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भशिशिरस्तपनो भास्करो रविः अग्निगर्भोदिधे पुत्रः शङ्खशिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुःसामपारकः खनवृष्टिरपां मित्रो विन्ध्यवीधिप्लवङ्गमः आतपीमण्डली मृत्युपिङ्गळः सर्वतापनः कविर्विश्वो महातेजा रक्तसर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नम पद्मप्रबोधाय मार्तांडाय नमो नमः ब्रह्मेशानच्युतेशाय सूर्याय आदित्यवर्चसे भास्वदे सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषाम्पदये नमः तप्तचामीकराभाय वन्यये विश्वकर्मणे नमस्तमोभिनिघ्नाय ऋजये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष तुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशक्रतवश्चैव क्रतूनां फलमेव च ज्ञानिकृत्यानि लोकेषु सर्व एष रविप्रभुः येनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव कूजस्वैनमेकाग्रो देवदेवं जगत्पतिं
एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथा गतम् एतच्छ्रुत्वा महातेज नष्टशोकोऽभवत्तदा धारयामास सुप्रीतो राघवप्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराजम्यश्रुचर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महदावते तस्य धृतोऽभवत् अथरविरवधन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपतिसंक्षयं विधित्वा सुरगणमध्यगतो वशस्त्वरेति सूर्यं सुन्दरलोकनाथममृतं वेदान्तसारं शिवम् ज्ञानं ब्रह्ममयं सुरेशम् अमलं लोकैकचित्तं स्वयम् इन्द्रादित्यनराधिपं सुरगुरुं त्रैलोक्यचूडामणिं विष्णुब्रह्मशिवस्वरूपहृदयं वन्दे सदा भास्करम् भानो भास्कर मार्ताण्डचण्डरश्मे दिवाकर आयुरारोग्यमैश्वर्यं विद्यां देहि नमोऽस्तु ते ॐ अस्य श्री आदित्यहृदयस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः श्री आदित्यात्मा सूर्यनारायणो देवता सर्वत्र जय सिद्ध्यर्थे जपे विनियोगः अथ ध्यानम् जयतु जयतु सूर्यं सप्तलोकैकदीपं किरणशमितपापं क्लेशदुःखस्य नाशम् अरुणनिगमगम्यं चादिमादित्यमूर्तिं सकलभुवनवन्द्यं भास्करं तं नमामि ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितम् रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्याभ्रवेद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वानरीन्वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मकोहेश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पादिगभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्धप्रजापतिः महेन्द्रो धनधक्कालो यमः सोमो यमाम्पतिः पितरो वसवः साध्या शशिनौ मरुतो मनुः वायुर्वह्निप्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यसविता सूर्यखकः पूषा गभस्तिमान् सुवर्णसदृशो भानु हिरण्यरेतादिवाकरः हरिदश्वसहस्रार्चि सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुः षष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भशिशिरस्तपनो भास्करो रविः अग्निगर्भोदिधे पुत्रशङ्खशिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुः सामपारकः खनवृष्टिरपां मित्रो विन्ध्यवीधिप्लवङ्गमः आतपीमण्डली मृत्युपिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तसर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नम पद्मप्रबोधाय मार्तांडाय नमो नमः ब्रह्मेशानच्युतेशाय सूर्याय आदित्यवर्चसे भास्वदे सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषाम्पदये नमः
तप्तचामीकराभाय वन्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुजये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष तुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशक्रतवश्चैव क्रतूनां फलमेव च ज्ञानिकृत्यानि लोकेषु सर्व एष रविप्रभुः येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव कूजस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नट्टशोकोऽभवत्तदा धारयामास सुप्रीतो राघवप्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराजम्यश्रुचर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महदावते तस्य धृतोऽभवत् अथरविरवधन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपतिसंक्षयं विधित्वा सुरगणमध्यगतो वशस्त्वरेति सूर्यं सुन्दरलोकनाथममृतं वेदान्तसारं शिवम् ज्ञानं ब्रह्ममयं सुरेशम् अमलं लोकैकचित्तं स्वयम् इन्द्रादित्यनराधिपं सुरगुरुं त्रैलोक्यचूडामणिं विष्णुब्रह्मशिवस्वरूपहृदयं वन्दे सदा भास्करम् भानो भास्करमार्ताण्डचण्डरश्मे दिवाकर आयुरारोग्यमैश्वर्यं विद्यां देहि नमोऽस्तु ते।